शनिबाधाविनाशाय घोरसन्तापहारिणे आननालयवासाय भूतनाथाय ते नमः धारिद्यजातानुगादीन् वृत्तिमाञ्जातिसङ्कटान् क्षिप्रं नाशय हे देवा शनिबाधाविनाशका भूतबाधा कामच्यवर्तिनमी कमा हालय त्वं महाबाहो सर्वदुःखविनाशका अवाच्यानि महादुःखान्यमेयानि निरन्तरम् सम्भवन्ति दुरान्तानि तानि नाशय मे प्रभो मायामोहान्यतानि सर्व करुणाकरा दूरीकुरु सदा भक्तः हृदयानन्ददायका अनेकजन्मसम्भूतान् पापपान् गुहेश्वरा चूर्णी कुरु कृपा सिन्धो सिन्धुजाकान्तसन्तते उन्मत्त्वोद्भूतसन्तापागादा कूपामहेश्वरा हस्तावलम्बं धरत्वा मां रक्ष रक्षशनैश्चरा देहि मे बुद्धिमैशिष्यं देहि मे नित्ययौवनम् देहि मे परमानन्दनं देवदेव जगत्पते इति शनिवादाविमोचन श्रीशबरीश्वराशष्टकरम्